ॐ षष्ठीस्तोत्रम् प्रियव्रत उवाच नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः शोभायै देवसेनायै षष्ठीदेव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः पारायै पारदायै च षष्ठीदेव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां बलाधिष्ठात्रिदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै कल्याण्यै फलदायै च कर्मणां षष्ठीस्तोत्रमिदं ब्रह्मन् यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रम् वरं सुचिरजीविनम् वर्षमेकं च या भक्त्या संयेतं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्ध्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं सुचिरायुष्यमन्तमेव षष्ठीमातृप्रसादतः काकवन्ध्या च या नारी मृतापत्या च या भवेत् वर्ष श्रुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः श्रीब्रह्मवर्तपुराणे प्रकृतिखण्डे प्रियव्रतकृतं षष्ठीस्तोत्रम् सम्पूर्णम्।